ॐ तद्विष्णुः परमं पदं सदा पश्यन्ति शूरय दिवीव चक्षुराततम् ॐ अया हि वरदे देवी त्र्यक्षरे ब्रह्मवादिनी गायत्रीश्छन्दसां मातर्ब्रह्मचनी नमस्ते ॐ कुमारी ऋग्वेदजूतां ब्रह्मरूपां विचिन्तयेत् हंसस्थितां कुशहस्तां सूर्यमण्डलसंस्थितां ॐ मूर्धन्ये विष्णुरूपां चर्कस्थां पीतवासनं जुर्वेदां सूर्यमण्डलसंस्थितां ॐ शान्तिः शिवरूपां च वृद्धां विश्ववाहिनीं सूर्यमण्डलमध्यस्थां सामवेदसमुचितां ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ महेशोदनोत्पन्ना विष्णुहृदयसम्भवा ब्रह्मणा समनुज्ञाता गच्छति यदिच्छा ॐ जवाकुसुम शङ्काशं कश्यपेयं महद्युतिं ध्वन्तारिं सर्वपापघ्नं प्रणहुतस्मि दिवाकरम् ॐ यदक्षरं परिभ्रष्टं मात्राहीनं च तपेद पूर्णं भवतु तत्सर्वं तत्प्रसादात् सुरेश्वरी करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालिकां दक्षिणां दिव्यां मुण्डमालाविभूषितां शब्दश्चिह्नशिरःखड्गो वामार्धौ कराम्बुजां अभयं वरदं चैव दक्षिणोर्ध्वाकानिकां वहामिव प्रभां तथा चैव दिगम्बरीं कण्ठावसक्तमण्डालिकलद्रुदचर्चितां कर्णावतं शतानीतो शपयुग्मभयानकां घोरद्रंष्ट्रां करालस्यां पीनन्नतपयोदरां शवानङ्करसङ्घातकृतकाञ्चीं हसन्मुखीं श्रीकद्वयोगलद्रक्तधारा विस्फुरिताननां घोररावां महारौद्रीं कृशानलयभासिनीं बालार्कमण्डलाकारलोचनधृतयान्वितां तन्तुरां दक्षिणव्यापी लम्बवान् कच्छोच्यां सौरभमादिहृदयोपरि संस्थितां शिवाभिर्घोररावाभिस्तुतिकुसमन्वितां महाकालेन च विपरीततातुरां सुखप्रसन्नवदनां स्मरणसररुहां एवं संचिन्तयेत् कालीं धर्मुकां समृद्धिदाम् ॐ क्रीं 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 ॐ ह्रीं दक्षिण कालिके क्रीं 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 ॐ ह्रीं स्वाहा ॐ क्रीं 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 ॐ ह्रीं दक्षिण कालिके क्रीं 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 ॐ ह्रीं स्वाहा ॐ क्रीं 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 ॐ ह्रीं दक्षिण कालिके क्रीं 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 ॐ ह्रीं स्वाहा ॐ क्रीं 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 ॐ ह्रीं दक्षिण कालिके क्रीं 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 ॐ ह्रीं स्वाहा ॐ क्रीं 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 ॐ ह्रीं दक्षिण कालिके क्रीं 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 ॐ ह्रीं स्वाहा ॐ क्रीं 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 ॐ ह्रीं दक्षिण कालिके क्रीं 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 ॐ ह्रीं स्वाहा ॐ क्रीं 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 ॐ ह्रीं दक्षिण कालिके क्रीं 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 ॐ ह्रीं स्वाहा ॐ क्रीं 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 ॐ ह्रीं दक्षिण कालिके क्रीं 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 ॐ ह्रीं स्वाहा ॐ क्रीं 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 ॐ ह्रीं दक्षिण कालिके क्रीं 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 ॐ ह्रीं स्वाहा ॐ क्रीं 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 ॐ ह्रीं दक्षिण कालिके क्रीं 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 ॐ ह्रीं स्वाहा प्रभुमीश मनीष मशेष गुणं गुणहीन महीश गुणाभरणं रणनिर्जित दुर्जय दैत्यपुरं प्रणमामि शिवं शिवकल्पतरुं
गिरिराजसुतान्वितवामतनुं तनुनिन्दितराजतभूमिधरं विधिविश्वशिरस्थितपादयुगं प्रणमामि शिवं शिवकल्पतरुं शशलाञ्छनरञ्जितशनमुकुटं कुटिलम्बितसुन्दरप्रीतिपटं शिरशैवलिनीकृतपूतजटं प्रणमामि शिवं शिवकल्पतरुं नयनोत्रयभूषितचारुमुखं कुपद्मविनिन्दितकोटिविधुं विदुखण्डविमण्डितभालतटं प्रणमामि शिवं शिवकल्पतरुं वृषराजनिकेतनमादिगुरुं गरुडासनमार्दिविनाशकरं वरदाभयशूलविषाणधरं प्रणमामि शिवं शिवकल्पतरुं करध्वजमत्तमतङ्गहरं करिचर्मविलासविशेषकरं स्फुरद्भुतकीकशमल्लधरं प्रणमामि शिवं शिवकल्पतरुं जगदुद्भवपालननाशकरं करुणीशगुणत्रयरूपधरं प्रियमाधवो साधुजनैकगतिं प्रणमामि शिवं शिवकल्पतरुं शतव्याकुलसेवकरञ्जनकं साधुसाधको नयनप्रदानकरं शृङ्गारघन श्रीचन्द्ररूपं प्रणमामि शिवं शिवकल्पतरुम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमितुर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिबन्धनं मृत्युर्मुक्षीयमामृतात् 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 ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिबन्धनं ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिबन्धनं मृत्युर्मुक्षीयमामृतात् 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 ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिबन्धनं मृत्युर्मुक्षीयमामृतात्